नमस्कार, मैं डॉक्टर राजकुमार संस्कृत सौरम चैनल में आप सभी विद्वतजन सभी छात्र छात्राओं का स्वागत करता हूं। यदि आप मेरे चैनल पर पहली बार आए हैं तो मेरे चैनल को सब्सक्राइब लाइक कर लें, जिससे संस्कृत के सभी ग्रंथों का पंक्तिशः अध्ययन एवं विशिष्ट व्याख्यानों का आप श्रवण कर सकें, सुन सकें, उसका लाभ उठा सकें। संस्कृत के प्रचार प्रसार के लिए इस वीडियो को अधिक से अधिक आप शेयर करें, जिससे सभी संस्कृत अनुरागियों को इसका लाभ मिल सके। प्रातः स्मरणीय परम पूज गुरुजी का संस्कृत सौरम चैनल में हृदय से हार्दिक स्वागत एवं अभिनंदन करता हूँ। आइए गुरुजी के श्रीमुख से ग्रंथ का पंक्तिशः अध्ययन करें। धन्यवाद। यत् पाद पंकज रज परिमार्जितेषु चेतस्सु दर्पण तला मलतांगतेषु शब्दार्थ संपद उदार तरा स्फुरन्ति विघ्नच्छिदेस्तु भगवान सगणादिनाथः। अच्छिन्न मेखल मलब्ध दृढ़ोप गूढ़ अप्राप्त चुंबनम अवीक्षित वक्त्र कांते कांता विमिश्र वपुष कृत विप्रलंब संभोग सख्यमिव पातु वपु पुरारेः। संस्कृत शौर्यम इत्यस्य फेसबुक पटलस्य माध्यमेन इदानीं समायोज्यते आचार्य आनंदवर्धनस्य ध्वन्यालोकस्य प्रथमोद्योतस्य पाठः। संस्कृत शौर्यस्य ये तावत् प्रवर्तकाः सन्ति राजकुमार पटेल महाभागाः, तेषाम् अनुरोधं स्वीकृत्य इदानीं ध्वन्यालोकस्य सलोचनस्य प्रथमोद्योतस्य पाठः अस्माभिः प्रारभ्यते। अस्मिन् फेसबुक पटले इतः पूर्वं ध्वन्यालोकम् अधिकृत्य मम एकं विस्तृतं व्याख्यानम् आयोजितम् आसीत्। व्याख्यानस्यास्य इदानीं तावत् एतत् द्वितीयं चरणं, यत्र पुनः मूलस्य पाठो विधीयते। पूर्वस्मिन् व्याख्याने मया प्रथमोद्योते ये विषयाः आचार्य आनन्दवर्धनाचार्येण प्रतिपादिताः, तेषां विषयाणां विस्तरेण व्याख्यानं विहितमासीत्। सम्पूर्णोऽपि विषयः प्रथमोद्योतस्य मया उपस्थापितः। तदनन्तरम् इदानीं तावत् कारिकाम् अधिकृत्य वृत्तिमधिकृत्य एवञ्च अभिनवगुप्तपादाचार्यस्य यद् लोचनं वर्तते, व्याख्यानं विस्तृतं व्याख्यानं वर्तते, तस्य मुख्यान् शान् अधिकृत्य इदानीं तावत् पाठः प्रारभ्यते। ध्वन्यालोकः अत्यन्तं प्रसिद्धः ग्रन्थः। सम्पूर्णेऽपि भारते सर्वेष्वपि विश्वविद्यालयेषु सर्वेष्वपि महाविद्यालयेषु मन्ये तावत् ध्वन्यालोकस्य प्रथमोद्योतः पाठ्यक्रमेषु निर्धारितः वर्तते। तेषु तेषु विश्वविद्यालयेषु महाविद्यालयेषु च विद्वांसः अस्य अध्ययनम् अध्यापनं च कुर्वन्ति। अतएव अस्य प्रायः सर्वत्रैव अभ्यासः वर्तते। प्रथमोद्योते ये विषयाः वर्तन्ते ते विषयाः अत्यन्तं प्रचलिताः, छात्राः तैः विषयैः परिचिताः सन्ति, तथापि तेषां यथाशक्ति व्याख्यानमिदानीम् अस्माभिः विधीयते। साहित्यशास्त्रस्य षट् सम्प्रदायाः अत्यन्तं प्रसिद्धाः। एतेषु रसः, अलङ्कारः एवञ्च ध्वनिः इत्येते त्रयः सम्प्रदायाः वर्तन्ते। अवशिष्टाः ये अवशिष्टानि च यानि वर्तन्ते तानि प्रस्थानानि सन्ति रीतिः, वक्रोक्तिः, औचित्यञ्च। ध्वनिसम्प्रदायात् पूर्वं
रससंप्रदायः अलंकारसंप्रदायः रीतिसंप्रदायः आचार्यैः प्रवर्तितः। तुरीयश्चास्ति ध्वनिसंप्रदायः। इतः पूर्वं त्रयः संप्रदायाः प्रवर्तिताः। तुरीयः चतुर्थः सिद्धान्तः वर्तते, ध्वनिसिद्धान्तः। ध्वनिसिद्धान्तस्य प्रवर्तकास्सन्ति आचार्याः आनन्दवर्धनाः। तेषाम् अत्यन्तं प्रसिद्धः ग्रन्थोऽस्ति ध्वन्यालोकः, चतुर्षु उद्योतेषु विभक्तः, यत्र पुनः आचार्यचरणैः ध्वनितत्त्वस्य विस्तरेण व्याख्यानं विहितम्। रससंप्रदायः अत्यन्तं प्रसिद्धः, अलङ्कारसंप्रदायः अत्यन्तं प्रसिद्धः, किन्तु नवमशताब्द्यां यथा आचार्य आनन्दवर्धनाचार्यैः ध्वनिसंप्रदाय प्रवर्तितः, ततः परं सम्पूर्णापि साहित्यशास्त्रस्य या परम्परा वर्तते सा तु ध्वनिपूर्ववर्तीपरम्परा एवं च ध्वनिपश्चाद्वर्तीपरम्परा एवं प्रकारेण समालोचकैः इतिहासकारैः विभज्यते। तो ध्वनिपूर्ववर्तिनः रुद्रटादयः भरतात् प्रारभ्य रुद्रटप्रभृतयः ये आचार्याः सन्ति ते ध्वनिपूर्ववर्तिनः सन्ति, एवञ्च ध्वनिपश्चाद्वर्तिनः सन्ति राजशेखरात् प्रारभ्य अभिनवगुप्तात् प्रारभ्य पण्डितराजजगन्नाथपर्यन्तम्, एवञ्च इदानीं यावदपि साहित्यशास्त्रस्य क्षेत्रे अभिनवाः ग्रन्थाः विरच्यन्ते। तो ध्वनिपरवर्तिषु अपि द्वैविध्यम् उपलभ्यते। केचन पुनः ध्वनिसिद्धान्तस्य समर्थकाः सन्ति, केचन पुनः ध्वनिसिद्धान्तस्य प्रत्याख्यातारः सन्ति। ध्वनिसिद्धान्तस्य समर्थकेषु मम्मटादयः अत्यन्तं प्रसिद्धाः सन्ति, किन्तु ध्वनिसिद्धान्तस्य ये प्रत्याख्यातारः सन्ति तेषु अत्यन्तं प्रसिद्धः आचार्यमहिमभट्टः। तेन व्यक्तिविवेक इति ग्रन्थः विरचितः, तत्र सम्पूर्णस्यापि ध्वनिसिद्धान्तस्य अनुमानस्य प्रक्रियायाम् अन्तर्भावो स्वीकृतः। अनुमानेऽन्तर्भावं सर्वस्यापि ध्वने प्रकाशयितुं व्यक्तिविवेकं कुरुते प्रणम्य शिरसा परां वाचम्। एवं प्रकारेण इत्यस्ति कश्चन संक्षिप्तः इतिहासः। अत्र पुनः ध्वनिसिद्धान्तस्य किं तावन्महत्त्वं वर्तते अनेन इतिहासेन प्रमाणीभवति। ध्वनिपूर्ववर्तिनः ये आचार्याः सन्ति तेषां मते काव्यात्मरूपेण शब्दस्य प्राधान्यं प्रतिष्ठितम्। आचार्यः दण्डिः स्वकीये काव्यलक्षणादर्शे ग्रन्थे कथयति, इष्टार्थव्यवच्छिन्ना पदावली काव्यम्। भामहोऽपि कथयति शब्दार्थौ सहितौ काव्यम्। एवं प्रकारेण शब्दस्य प्राधान्यं, शब्दस्य उल्लेखः काव्यलक्षणे विधीयते। पदावली काव्यम् इति यद् उच्यते तत्र पुनः शब्दस्य प्राधान्यम्। अत एव एते सर्वे मन्ये तावद् वैदिकाः आसन्, किन्तु आचार्य आनन्दवर्धनेन यः सिद्धान्तः प्रवर्तितः स चासौ सिद्धान्तः योऽर्थस्सहृदयश्लाघ्यकाव्यात्मेति व्यवस्थित एवं प्रकारेण तस्य विवेचनं विधीयते। अत एव अर्थस्य प्राधान्यं स्वीक्रियते आनन्दवर्धनाचार्यैः। ग्रन्थेऽस्मिन् भागत्रयं वर्तते। प्रथमः भागः वर्तते कारिकाभागः, द्वितीयः भागः वर्तते वृत्तिभागः, तृतीयश्च भागः वर्तते लोचनमिति अभिनवगुप्तपादाचार्यस्य विस्तृतं व्याख्यानम्। अत एव यः कारिकाभागः यश्च वृत्तिभागः उभयोरपि कर्ता एक एव इत्यस्य आलोचकाः समीक्षकाः विद्वांसः तावत् ऐकमत्यं न धारयन्ति। केचन कथयन्ति यत् कारिकाभागस्य रचयिता कोऽपि भिन्नः आचार्यः, वृत्तिभागस्य रचयिता कोऽपि भिन्नः आचार्यः, अत एव अनयोर्द्वयोरेव मध्ये नास्ति तावत् ऐकमत्यम्। किन्तु विचारे क्रियमाणे अस्माभिर्ध्वन्यालोकस्य कालिदाससंस्थानतः
सलोचनम यत् संस्करणम प्रकाशितम संपादितम संस्करणम आचार्य रेवा प्रसाद द्विवेदी भी सुसंपाद्य प्रकाशितम तस्मिन् संस्करणे का भागः आगमो इति समुद्घोष्यते। वृत्तिभागश्च आनंदवर्धन विरचितः एवञ्च लोचनं व्याख्यानं वर्तते विनोक्ता पादाचार्यस्य। तत्र आचार्यैः द्विवेदिभिः उच्यते यत् ग्रन्थेस्मिन् काव्यालोकाख्याः कारिकाः आगमागताः। ध्वनिसिद्धान्तस्य प्रवर्तकत्वात् ध्वन्यालोक इति नाम प्रचलितम्, किन्तु काव्यालोक इति नाम तत्र प्रसिद्धं वर्तते। काव्यालोक इति उल्लेखः तत्र प्राप्यते। तो काव्यालोक इति अर्णोक्तपादाचार्येणापि काव्यालोक इति उल्लेखो विधीयते ग्रन्थस्यास्य नाम। तो काव्यालोकस्य याः कारिकाः वर्तन्ते ताः कारिकाः आगमागताः, एवञ्च बौद्धेष्वपि एताः कारिकाः प्रचलिताः आसन्। त्रिवष्टिपीयाः ये बौद्धाः, त्रिवष्टिपीयाः तिब्बतदेशीयाः ये बौद्धाः, तत्र एताः कारिकाः समुपलब्धाः आसन् अव्यवस्थितरूपेण। ताः सर्वाः अपि व्यवस्थितरूपेण तैः प्रकाशिताः। तदनन्तरम् आचार्य आनन्दवर्धनेन एतासु कारिकासु वृत्तिः विरचिता। किं तत्र प्रमाणम्? यतो हि स्वयमेव अभिनवगुप्तः वृत्तिकारः मूलकृत कारिकाकारः वृत्तिकृत इत्येतेषां शब्दानां प्रयोगं करोति। इत्येतैः प्रमाणीभवति यत् वृत्तिकारः भिन्नः कारिकाकारः भिन्नः। तु कारिकाः कैः विरचिताः? तु तस्य विषये सनातनकवयः कथयन्ति यत् एताः सर्वाः अपि काव्यालोककारिकाः वर्तन्ते आगमात् आगताः। तु साहित्यशास्त्रस्य यः आगमः आसीत् प्राचीनः प्रसिद्धः, तत्र एताः कारिकाः आसन्। तासु कारिकासु आनन्दवर्धनाचार्येण वृत्तिः विलिखिता। किन्तु प्रायेण सम्पूर्णेऽपि साहित्यशास्त्रस्य क्षेत्रे सर्वैरपि ऐकमत्येन स्वीक्रियते यत् कारिकाभागस्य वृत्तिभागस्य उभयोरपि रचयिता एक एव आचार्यः। किन्तु यदि विचारो विधीयते तर्हि उभयोर्मध्ये कश्चन भेदः दृश्यते। इतिहासकारैः अस्य विषये, आलोचकैः अस्य विषये बहुविचारः।